हरिः ओम् नमः सर्वेभ्यः। अत्र यदा वयं श्रीमद्भगवद्गीताम् अध्येतुम् आरभामहे तदानीम् अस्माभिः एतदपि ज्ञातव्यं दर्शनम् इत्यस्य अपि ज्ञानं किञ्चित् भवेत् अस्माकं। तदानीं भगवद्गीतायाः अध्ययनं सुकरं भवति। अतः तत्र स्थूलपरिचयः अत्र मया उच्यते, परन्तु यदि भवन्तः विस्तरेण ज्ञातुम् इच्छन्ति भवन्तः स्वाध्ययनं कर्तुं शक्नोति अथवा तस्य चर्चां गणे अपि कर्तुं शक्नुमः। अस्तु, प्रथमं दर्शनं नाम किम्? अस्य विवरणं कथं दीयते इति चेत् दृश्यते अनेन इति दर्शनं। तन्नाम एतेन साधनेन किञ्चित् अस्माभिः दृश्यते। We can see something with this darshanam as an instrument. So तर्हि अत्र किम् अस्माभिः दृश्यते अथवा कस्य दर्शनं दर्शनेन भवति इति पृच्छामश्चेत् अत्र अस्मासु एते प्रश्नाः भवन्ति। वयं के, वयं किमर्थम् अत्र स्मः, जन्मनः पूर्वं कुत्र आस्म वयं, मृत्योः परं किं भवति, अत्र ईश्वरः कः, एवं सामान्यप्रश्नाः भवन्ति खलु। तेषाम् उत्तराणि यानि भवन्ति उत्तराणाम् एव अत्र दर्शनं अत्र दर्शनेन भवति। ओके, अत्र दर्शनं नाम दृश्यते इति दर्शनं। किं दृश्यते? अत्र एतेषां प्रश्नानाम् उत्तराणि तत्र दृश्यन्ते इति अर्थः। अतः सामान्यतया आङ्ग्लभाषया अस्य the loose translated word may be the philosophy is what it is related to. अत्र दर्शनमिति स्पष्टं पदम् उक्तमस्ति, दृश्यते अनेन इति। अस्तु, इदानीं यदि वयं दर्शनम् इति वयं वदामः, एतत् अस्माभिः सम्यक् अवगन्तव्यम्। अत्र दर्शनम् इति चिन्तयामः चेत् दर्शनं सर्वमपि पौरुषेयम् इत्येव भवति। प्रायशः क्वचित् किं भवति, दर्शनकर्तारः भगवतः अवताररूपेण गृहीत्वा तत्र अपौरुषेयत्वम् आरोप्यते, परन्तु वस्तुतः दर्शनं सर्वमपि कयाचित् व्यक्त्या कृतम् इति कारणेन तत्र पौरुषेयत्वमेव आश्रयते। ओके, सो दट् इस् प्रथमम्। अत्र दर्शनम् इत्यत्र कः विषयः भवति इति अस्माभिः ज्ञातम्। So it's a very common, it answers all the basic questions like who are we and why are we here and what happens after death or before birth, where we were and what is Paramatma or what is God. So all these basic questions are answered in the darshan. So तथा पश्यामः चेत् तत्र अस्माकं परम्परायां बहूनि दर्शनानि सन्ति। तत्रापि कानिचन दर्शनानि प्रसिद्धानि सन्ति। वयं ताम् आवलिं वयम् अग्रे पश्यामः। ततः पूर्वं यदि दर्शनम् इति वदामः चेत् तत्र दर्शनस्य लक्षणं किञ्चित् भवति। अत्र एतद् भवति चेत् एतद् दर्शनम् इति उच्यते। यथा वयं स्मृतेः लक्षणं किं, केनचित् ऋषिणा वेदतत्त्वं स्मृत्वा सरलरूपेण तदेव तत्त्वम् उपस्थाप्यते चेत् सा स्मृतिः इति उच्यते। तथा दर्शनस्य किञ्चित् लक्षणं भवति। यदि एते विषयाः चर्चिताः भवन्ति चेत् तत् दर्शनम् इति ज्ञायते। So when we say this is a darshanam, it must deal with certain things. So you should talk about certain things. Okay, so के विषयाः अथवा के अंशाः चर्चनीयाः सन्ति दर्शने इति एतत् वयम् एकवारं पश्यामः। तत्र प्रथमं जीवविषये चर्चा भवेत्। So we should talk about the life. So अत्र जीवः इत्युक्ते वयं सर्वे जीवाः, अनन्तरं जन्तवः जीवाः, पुनः सस्यानि अपि क्वचित् जीवाः इति मन्यन्ते। तथा जीवः कः, अत्र एषः अथवा एषः जीवः अत्र किमर्थम् आगतः, अयं विषयः स्पष्टं तत्र चर्चितः भवेत्। द्वितीयः विषयः तत्र जगतः विषये अपि
चर्चा कृता भवेत् तत्र। अत्र जगत् नाम यत् सर्वम् अस्माभिः अत्र दृश्यते तत्सर्वं जगदेव भवति। अत्र अस्माकं प्रकोष्ठः, सङ्गणकं इत्यस्मादारभ्य एतत् सर्वं पृथ्वी अपि जगदेव भवति। यत् सर्वम् अस्माभिः दृश्यते अथवा यत्र अस्माकं व्यवहारः भवति तत् जगत् इति उच्यते। अतः जगतः विचारः यत्र क्रियते तत् दर्शनम्। अत्र किमपि वा वक्तव्यम्। अत्र जगत् इत्युक्ते तद् दर्शनानुगुणं जगतः स्वरूपं किम्, किमर्थं जगदस्ति, किमर्थं वयम् अत्र जगति स्मः, एतत् सर्वम् अत्र चर्चनीयं भवति। तृतीयः विषयः ईश्वरः। अत्र ईश्वरनाम्ना तत्र सगुण ईश्वरः इति न उच्यते। अत्र ईश्वरः ब्रह्मा, ईश्वरः अथवा सत्स्वरूपं यत्किमपि तत्र तादृशः निर्गुण ईश्वरः एव अत्र उच्यते। अत्र ईश्वरः इस् कः ईश्वरः, ईश्वरः अस्ति वा नास्ति वा, ईश्वरः कः, एतत् तत्र चर्चनीयम्। प्रायशः केषुचित् दर्शनेषु ईश्वरस्य स्वीकारः न भवति, तस्य अङ्गीकारः न भवति, ईश्वरः नास्ति इत्येव केचन वदन्ति। तदपि वक्तव्यमेव। अत्र दर्शनं तेषां दर्शनं भवति चेत् ते तदेव केवलं तत्र ईश्वरः नास्ति इति वा तत्र वक्तव्यं भवति। तर्हि ईश्वरः अस्ति चेत् ईश्वरस्वरूपं किम् इत्यपि वक्तव्यं तत्र। अस्तु, अग्रे just because if a darshanam doesn't agree on the God, they cannot ignore this point and move on. So they should still address this point, saying that there is no Ishvara as per our darshana. So they should actually touch this topic. Okay, and agre sambandhah. अत्र एतेषां त्रयाणां सम्बन्धः कः तस्य दर्शनानुसारम्। अत्र जीवजगतोः सम्बन्धः कः, जगतीश्वरयोः सम्बन्धः कः, जीवेश्वरयोः सम्बन्धः कः, एतत् सर्वं तत्र स्पष्टम् उपस्थापितं भवेत् दर्शने। अन्यः विषयः बन्धस्वरूपं किम्। अत्र क्वचित् तत्र बन्धः नास्ति इति उच्यते, क्वचित् बन्धः अङ्गीक्रियते। अत्र संसारबन्धः वा बन्धस्वरूपं किं, कुत्र वयं बद्धाः स्मः इत्यपि तत्र वक्तव्यं भवति दर्शनेन। अनन्तरं मोक्षस्वरूपमपि वक्तव्यम्। इत्युक्ते बन्धः भवति चेत् तर्हि तत्र मोक्षः कथम्। अत्र मोक्षस्वरूपम् इत्युक्ते यत्र केषाञ्चन मतानुसारं स्वर्गलोकप्राप्तिः मोक्षः इति उच्यते, क्वचित् तत्र मृत्युः एव मोक्षः इति उच्यते यथा सार्वकं मतानुसारं, क्वचित् तत्र ज्ञानमेव मोक्षः इति उच्यते। अतः किमपि तत्र मोक्ष स्वरूपं किम्, अत्र अनेन दर्शनेन मोक्षः कः भवति तद् वक्तव्यं भवति। अग्रे मोक्षसाधनं किम्। अस्तु, मोक्षप्राप्त्यर्थं किं करणीयं, मया कानि कार्याणि अथवा किम् आश्रयणीयं मया, तदपि तत्र चर्चितं भवेत्। एवम् एते अंशाः स्थूलांशाः भवन्ति। एते अंशाः दर्शने अवश्यं चर्चिताः भवेयुः, तदानीमेव तद्दर्शनम् इति अङ्गीक्रियते। परन्तु अत्र प्रायशः केषाञ्चन बन्धस्वरूपमेव न स्यात् अथवा मोक्षस्वरूपमेव न स्यात्, तथापि तत्र वक्तव्यं तैः अत्र मोक्षः नास्ति अथवा पुनः पुनर्जन्म भवति, तत् किमपि तथा वक्तव्यमेव भवति। परन्तु एते अंशाः स्पर्शनीयाः दर्शनकर्तृभिः। अस्तु, इदानीं कानिचन दर्शनानि वयं पश्यामः। अत्र प्रथमतया तत्र भेदद्वयम् अत्र अङ्गीक्रियते। एकं नास्तिकम्, अपरम् आस्तिकम् इति। अत्र आस्तिकं नास्तिकम् इत्येतत् पदद्वयमपि तद्धितान्तं पदम्। अत्र अस्ति नास्ति इत्येताभ्याम् एतत् पदद्वयम् आगतम्।
अत्र नास्तिकदर्शनं नाम तस्मिन् दर्शने कस्यचित् अथवा किमपि तत्र नास्ति इति ते अनुमन्यन्ते। आस्तिकदर्शने तत्र पुनः किमपि अस्ति इति ते अनुमन्यन्ते। अत्र सामान्यतया लोके नास्तिक आस्तिक लक्षणं कथम् उच्यते? ईश्वरः अस्ति इति एतद् यैः अङ्गीक्रियते तद् दर्शनम् आस्तिकम्, अथवा ईश्वरः नास्ति इति यैः अङ्गीक्रियते तद् दर्शनं नास्तिकम् इति अनुमन्यते। परन्तु अत्र कश्चन भेदः अत्र शास्त्रे दृश्यते। अत्र वयम् अस्माकं परम्परा वेदपरम्पराधिकारणेन वेदानुगुणम् अस्य लक्षणं दीयते। सो नास्तिकं नाम वेदानां प्रमाणत्वं यत्र नाङ्गीक्रियते तद् नास्तिकं भवति। यत्र वेदानां प्रमाणत्वं स्वीक्रियते तद् आस्तिकं भवति। अत्र स्पष्टम् अवगन्तव्यम्, अत्र वेदानां प्रमाणत्वमेव, अत्र वेदाः इति साक्षात् न उक्तम्। इत्युक्ते नास्तिकदर्शने वेदानां प्रमाणत्वं न स्वीक्रियते एव, इत्युक्ते ते वेदान् तिरस्कुर्वन्ति इति न, परन्तु वेदान् ते वेदानाम् उपेक्षां कुर्वन्ति इत्येव स्वीकरणीयम्। अतः नास्तिकम् इत्यत्र दर्शनत्रयं द्रष्टुं शक्नुमः, जैनं, बौद्धं, चार्वाकं। तथा आस्तिकम् इति वदामः चेत् ते वेदानां प्रमाणत्वं स्वीकुर्वन्ति। अत्र वेदान् साक्षात् स्वीकुर्वन्ति वा न वा तद् भिन्नं, परन्तु वेदेषु उक्तविषयाणाम् अथवा उक्तविषयान् प्रमाणत्वेन स्वीकुर्वन्ति। इदानीं सत्यं वद इति अस्ति चेत् तद् वेदवाक्यम् इति ते अङ्गीकुर्वन्ति, परन्तु तेषां मूलं साक्षात् वेदाः भवितुम् अर्हन्ति अथवा अन्यदपि भवितुम् अर्हति, परन्तु वेदप्रमाणत्वं ते स्वीकुर्वन्ति. They accept Vedas, but it is not necessarily that they will directly take Vedas as a base and they build on top of it. अस्तु, अतः नास्तिकदर्शनं पश्यामः चेत् तत्र जैनं, बौद्धं, चार्वाकं भवति। पुनः अग्रे आस्तिकदर्शनेषु कानिचन उदाहरणानि। तत्र वस्तुतः अनेकानि दर्शनानि सन्ति नास्तिकपक्षे तथा आस्तिकपक्षे अपि, परन्तु तत्र आस्तिकपक्षे षड्दर्शनानि प्रसिद्धानि सन्ति। न्यायदर्शनं, वैशेषिकदर्शनं, योगदर्शनं, साङ्ख्यदर्शनं, पूर्वमीमांसादर्शनं, उत्तरमीमांसादर्शनम्। अत्र पूर्वमीमांसा उत्तरमीमांसा एतौ द्वौ विहाय अन्यानि यानि दर्शनानि सन्ति, न्यायवैशेषिक योग साङ्ख्यदर्शनानि, तत्र साक्षात् वेदानां स्पर्शः न भवति, परन्तु वेदस्य प्रमाणत्वं स्वीक्रियते। परन्तु पूर्वमीमांसा उत्तरमीमांसा इत्यत्र साक्षात् वेदाः एव तत्र मूलं भवति। अत्र पूर्वमीमांसा इति उच्यते चेत् तत्र अस्माभिः दृष्टं वेदाः स्थूलतया द्विधा विभक्ताः सन्ति, कर्मकाण्डं, ज्ञानकाण्डम् इति। अत्र पूर्वमीमांसायाः मूलं तु कर्मकाण्डं भवति, उत्तरमीमांसायाः मूलं वेदान्तभागः ज्ञानकाण्डं तत्र भवति मूलम्। अस्तु, अग्रे उत्तरमीमांसायामपि पुनः तत्र विभिन्नाः सम्प्रदायाः सन्ति। तत्रैव द्वैतम्, अद्वैतं, विशिष्टाद्वैतं तत्सर्वं भवति। अतः अत्र द्वैतम्, अद्वैतं, विशिष्टाद्वैतम् इत्यत्र सर्वत्रापि मूलम् उत्तरमीमांसा एव, अत्र वेदान्तः एव साक्षात् तत्र मूलं भवति। पुनः अत्र विशेषतया प्रत्येकं दर्शनस्य ज्ञानं प्राप्तुम् यदि भवन्तः इच्छन्ति तद् आन्लैन् माध्यमेन प्राप्तुं शक्नुवन्ति। यदि आवश्यकं चर्चां अपि कर्तुं शक्नुवन्ति गणे। अस्तु, अयमेव अत्र पुनः एतत् सर्वम् अत्र दर्शनम् अस्तु, दर्शनस्य लक्षणं दृष्टवन्तः, दर्शनानि कानि इत्यपि वयं दृष्टवन्तः। एतत् सर्वं किमर्थम् अत्र भगवद्गीतायाः अध्ययने किमर्थम् एतत् सर्वम् अवगन्तव्यम् इति चेत्, यदि वयं पूर्वं गत्वा पश्यामः चेत् अत्र
अस्माभिः दृष्टं श्रीमद्भगवद्गीता इत्ययं ग्रन्थः अत्र इत्यत्र सम्पूर्णवेदस्य सारः अस्ति इति अस्माभिः दृष्टं। सम्पूर्णवेदस्य सारः नाम तत्र कर्मकाण्डस्य तथा ज्ञानकाण्डस्य उभयोः अपि सारः तत्र भवत्येव। तर्हि ज्ञानकाण्डम् इत्यत्र विषयः तु आत्मविषयः एव, आत्मज्ञानम् इत्येव तत्र विषयः भवति। परन्तु अत्र आत्मज्ञानम् इति यदि वदामः चेत् तत्र अवगमने एते विषयाः अपेक्षिताः भवन्ति। तत्र आत्मज्ञानावगमने जीवज्ञानं, जगज्ञानम्, ईश्वरज्ञानं, पुनः तेषां मध्ये सम्बन्धः, पुनः तत्र मोक्षः कः, तत्र किं साधनं भवति मोक्षप्राप्त्यर्थं, तत्सर्वं तत्र चर्चितं भवति। परन्तु तत्र विषयस्वीकारे एव भेदः भवति दर्शनानुगुणं. So in each darshana they understand these things differently, but these things are discussed in the Jnana Kanda, and it is also reflected in the Bhagavad Gita. So to understand these things thoroughly, we definitely need the help of darshanams here. But every darshana has its own definition for these things, and they relate these things in a different way. So it is all up to the individual, whichever darshana the individual is interested in. So they can actually understand that Jnana Bhaga of Bhagavad Gita according to that. But as per the poll that I have conducted in the group, I see that most of you are actually inclined towards the Advaita. So probably we'll also try to see a bit of, we try to understand the Jnana Kanda or Jnana portion of Bhagavad Gita from the perspective of Advaita. And also wherever it makes a significant difference when we compare it to Visishtadvaita, Advaitam, we'll also try to do that sparsha of that as well. But the general idea here is it's always, as a beginner, it's always better to know any one darshana completely from all these perspectives. Then you can compare with other darshanas how they are different from the one that you learned. And then you can finally decide which one is convincing to you, and you can start following it. So that's the way it actually works. Astu. So atra prashnaः सन्ति वा? नमस्ते महोदय. नमस्ते. अत्र अहम् अद्वैतमेव चितवती यथा पोल आगच्छति तर्हि, परन्तु इति अहं ज्ञातुम् इच्छामि. द्वैतम् अद्वैतं किञ्चित् अवगमनम् अस्ति. विशिष्टाद्वैते भेदः वदतु कृपया. So Dvaitam is very clear. It's a distinction. There are two things, and Advaitam is everything is one, and Yes. the Jagat is Nitya. Yes. And Visishtadvaita, there is nothing is neglected here. Everything is part of Narayana. So that's what the Visishtadvaita's high level concept. Yeah. अस्तु महोदय, धन्यवादः. So even Visishtadvaita, it's again similar to Advaita. It's only one thing. But everything that we see, everything is part of that one thing. That's what Visishtadvaita says. Namaskar Mahodaya. Namaskara. Tratu Visishtadvaitam iti, like you say, some special qualities of Brahman, not in Sagunam, but it's taken as Nirguna Brahman. Yeah, right. And that is considered as the soul, and that's what Bhagavad Gita talks, right? That's what I was thinking. Am I right or wrong? I don't know. No, that's what. When we say the Bhagavad Gita can be interpreted with any of these darshanas. Oh. Yeah, so if you see the Dvaita commentaries of Bhagavad Gita, the same Jnana Shloka, anything if you take, they try to prove their principle with the same shloka. Each one of them, they do the same thing. Dvaita, Advaita, and Visishtadvaita. Oh, it can be discussed in any... It's just about interpretation of the shlokas according to their principles. So there are few shlokas in our chapter 2. If you read the commentaries of these three, right, you can clearly find how the same shloka is interpreted differently according to these three darshanas. So actually, Adi Shankara discusses Advaita, and Ramanujar, he discusses Visishtadvaita, but that also with the commentary also. I didn't know that. Thank you, Mahodaya. Yeah. The shloka is same, but they take interpret it in a different way. That's it. Very interesting.
धन्यवादः. So that's why this is all actually the Paurishayam. It's not Apaurishayam. So we cannot, say which one is right or wrong. It goes with the belief actually. नमो नमः. Namah. मम प्रश्न दर्शन इत्यस्य विषये नास्ति, किन्तु प्रस्थानत्रयस्य विषये अहं प्रष्टुमिच्छामि. तत्र भवान् उक्तवान् बादरायणः ब्रह्मसूत्राणि रचितवान् इति. मम प्रश्नः अस्ति, बादरायणः एव व्यासः खलु? व्यासस्य नामान्तराणि बहूनि सन्ति. तत्र पाराशर्य, कृष्णद्वैपायनः, कृष्णः, बादरायण इत्यपि अस्ति खलु? बादरायणः व्यासः भिन्नः वा? तदेव मम प्रश्नः महोदय. So when you say Vyasa, it's a very generic name actually. If you see the Vyasa padasya vyutpattim pashyama chet yaha vyavasthapayati athva saha Vyasaha iti uchyate. So one who arranges the things is Vyasa. So it's not necessarily a single person or something like that. So one who does the job of arranging them in a right order is generally called as Vyasa as per the Shabda Prayoga. And in that way, if you see all the Puranas and wherever we don't know author, we generally attribute it to Vyasa. So it may be a same person or it may be different ones. Does that answer your question? अवगतं महोदय, धन्यवादः. Yes. And most of these terms, especially the Brahma or any such terms in our parampara, it's not specifically pointing to a single entity or person. It's generally someone who possesses that quality gets that name. That is how the entire Shastra works here. So the similar to Vyasa, anybody who does the job of arranging the things, he generally is called as Vyasa. The same way, anybody possesses the quality of certain qualities of Indra, he is again called as Indra, right? So that is how the overall things work here. I think this is all I wanted to cover as part of the first session. It's a very brief introduction about these things I wanted to cover. So tomorrow's session, श्वः वयं भगवद्गीतायाः लघु परिचयं वयं प्राप्नुमः. ततः परम् अहं चिन्तयामि तत्र ध्यानश्लोकः गीतामाहात्म्यमस्ति. यदि भवन्तः इच्छन्ति तदपि एकवारं पठिष्यामः. यदि भवन्तः न इच्छन्ति तर्हि वयं तत् त्यजामः. सो भवन्तः सूचयन्तु गणे यदि भवन्तः ध्यानश्लोकस्य अध्ययनं कर्तुम् इच्छन्ति वा पदशः, अथवा वयं साक्षात् गीतां प्रविशामः वा इति. अद्यतनसङ्क्षेपः, वयं लघुवर्गस्य परिचयं प्राप्तवन्तः, तथा श्रीमद्भगवद्गीतायाः परिचयम्, अनन्तरं दर्शनस्य परिचयमपि वयं प्राप्तवन्तः. अस्तु, धन्यवादः. वयं श्वः पुनः मिलिष्यामः.